ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಓಂ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಸರಸ್ವತ್ಯೈ ನಮಃ. ಓಂ ನಮೋ ಭಗವತೆ ವಾಸುದೇವಾಯ. ಓಂ ಶ್ರೀ ಕೃಷ್ಣಾಯ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಅಥ ಶ್ರೀಮನ್ನಾರಾಯಣೀಯಂ ಏಕಾದಶಂ ದಶಕಂ ಸನಕಾದೀನಾ ವೈಕುಂಠಪ್ರವೇಶವರ್ಣನಂ ಜಯ ವಿಜಯ ಶಾಪವರ್ಣನಂ ಹಿರಣ್ಯಕಶಿಪು ಹಿರಣ್ಯಾಕ್ಷೋತ್ಪತ್ತಿವರ್ಣನಂ ಕ್ರಮೇಣ ಸರ್ಗೆ ಪರಿವರ್ಧಮಾನೆ ಕದಾಪಿ ದಿವ್ಯಾಸನಕಾದಯಸ್ತೆ ಭವದ್ವಿಲೋಕಾಯ ವಿಕುಂಠಲೋಕಂ ಪ್ರಪೇದಿರೆ ಮಾರುತಮಂದಿರೇಶ मनोज्ञनैः श्रेयस्स काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाञ्च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाशयौ तौ हरिस्मृतिर्नोस्त्वितिने मतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराम सुमूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवेत्स्त्रिभिर्माम् उपेतमित्यातपृपण्यगादीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरा उदितौ द्वितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्ययौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वाम् भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिलगुरो भगवन्नमस्ते. नारायणाखिलगुरो भगवन्नमस्ते. I think the net is a little bit lagging, Bhagini. Can you say the one more time the heading? Sanakadina Vaikunta. सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च. Okay. I didn't hear it properly. The fourth sloka, fourth pada. हरिस्मृतिर्नो स्त्वितिने मतुस्तान्
And sixth, third Bhagini. Sixth Samrambhayogen. Sixth, correct. third, 6.3, right? Mm. Samrambhayogena bhave stribhirmam. Bhavais. Bhavais. Bhave. Bhavais. I Bhavais. think yeah. It is sometimes it sounds as a It is bhavais. bhave. Bhavais. Yeah, I'm thinking. Yeah. Bhavais Bhavais. stribhirmam. Tribhirma. It flow or sometimes it hearing as a bhave. Okay. Ninth, 9.4. 9.4. Chachara garvad vinadant gadavan. Okay. 10.2. Nishamya babhrama gaveshayam stvam. Okay. Very good. Dhanyawad. You can go, Bhagini. Saraswati Bhagini. अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपुः हिरण्योत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसः खाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतम् मुनीश्वराः प्रापुरतीत कक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेम तुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पित चारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ सम्भ्रम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्थ कृपन्यगादीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्दान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन् ननवाप्तवैरी भवत्
प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वाम् भक्तैकदृश्य सकृपा निधे त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Uttamam Bhagini. Can you say one more time the same thing, the title Bhagini? Sanakadina. सनकादीना वैकुण्ठ प्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनञ्च. Okay, I didn't get it. Ninth, third pada. Oh, no, sir, that is not fine. 10 first pada. 10 ततो जलेशात् सदृशं भवन्तं. Okay. So, Sadrusham, something like a flow level. That is the only mistake, Bhagini. Uttamam Bhagini. Sarada Bhagini, can you recite one time on the third 9.3 Bhagini? One time. Sorry, I know you probably took the paper out one time. Yeah, 9.3. Yeah. 9.3. 9.3. भवत् प्रियाङ्क्ष्माक् सलिले निमज्य Priyam. And first time, Priyam Sanamari. Priyam. Anushara. Priyanshma. Dhanyavad. I put it on for you, then I forgot to. Dhanyavad, Bhagini. Dhanyavad.